शम्भवे शम्भवे नमो नमः शम्भवे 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 तमयो भवे मयो भवे च शम्भवे तमयो भवे शम्भव इति शम्भवे तमयो भवे मयो भवे तमयो भवे तमयो भवे आय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां उत्तरायणे श्रीस्मरितौ महामाङ्गल्यप्रथमातोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्पुतते नमः नाते रुद्रशिवाचङ्कुरघोरापापदाशिवी दन्तमया गिरिदन्ता विजागती जामि पुङ्गिरिदन्तास्ते विभर्गतवे शिवाङ्गिरिद्रताङ्कुरुमायित्वा विजयं धनुः कपर्दियो विशल्यो बाणवान्मुदाहार्याः सादिष्टो मृडत्वाङ्गन्धर्वा आगणत्वामिन्द्रत्वां बृहत्वत् जगदेवे पुत्र्यायुगन्नो अस्तुत्र्यात् नमो पिल्गिने चकवचिने च नमो हर्मिणे च परुणे च नमः सुताय च सुतसेनाय देवता परुणो दे कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि तिरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर महादेव।